पादानां भूमिरेवावलम्बनम् त्वयि जातापराधानम् त्वमेव शरणं शिवे शिवशक्त्या यदि भवति तः प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अत स्वामाराध्यां णन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवन्देव न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिं चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अत हरिहरविरि भिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेव खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिं कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिं चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अत णन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवन् कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिं चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्ता प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अत हरिहरवि वा कथमकृतपुण्य कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवन् खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिं चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यतो यदि भवति शक्तः प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अत स्तोतुं वा कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदे खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिं प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति शक्त्या यदि भवति शक्ता प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अत रिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अत स्वामाराध्यां हरिहरविरिं चादिभिरपि प्रणन्तुं स्तोतुं कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्ता प्रभवितुं न चेदे वन्देवो न खलु अतस्त्वामाराध्यां हरिहरविरिं चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति शिव यदि भवति शक्तः प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अत हरि कृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि तस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अत स्वामाराध्यां प्रणन्तुं स्तोतुं वा प्रभवति शिवशक्त्यायुक्तो यदि भवति शक्ता प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिं चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति शिवशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवन्देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्या हरिः वीरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति भूमौ स्खलितपादानाम् भूमिरेवावलम्बनं त्वयि जाता पराधानां त्वमेव शरणं शिवे